नाम स्तोत्रम् आषाढस्य शिशाढस्य ध्रुवथ हरिणो हरः बपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापतः शिरोहारी विमर्शस्य शर्वलक्ष्मणलक्षितः अक्षस्य रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहु कर्कशः रत्नप्रभूतो रत्नाङ्गो महानव निपाणवे मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपो निधिः आरोहणो धीरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनुपदः न्यायनिर्वपनपादः पंडितो ह्यचलोपमः बहुमालो महामालः शशिहरसुलोचनः विस्तारो लवणकोपः स्त्रीजुगशफलोदयः त्रिलोचनो विषन्नाङ्गो मणिबेधो जटाधरः बिन्दुर्विसर्गसुमुखः शरशर्वायुधशः निवेदनसुखाजातः सुगन्धारो महाधनुः गन्धपाले च भगवान् उत्थान सर्वकर्मणां मन्थानो बहुलोबायुः सकल शर्वलोचनः तलस्थालकरस्थाले ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोकशर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डे कुण्डे विकुर्वनः हर्यक्षकगभो वज्रे शतजिह्वसहस्रपात् सहस्रमूर्धा देवेन्द्रः शर्वदेवमयो गुरुः सहस्रबाहो शर्माङ्गः शरण्यशर्वलोककृत् पवित्रं त्रिककृन्मन्त्रः कनिष्ठकृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतग्निपाशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलद्भवः गवस्त्वेर्ब्रह्मकृत् ब्रह्मे ब्रह्मवेद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा दिग्मतेजाशयम्भुवः ऊर्ध्वगात्मा पशुपतिः वातारङ्गा मनोजवः चन्दने पद्मनालाग्रः शुरभोत्तरणो नरः कर्णिकार महासर्गवे नीलमोले पिराकधे उमापतेरुमाकान्तो जाह्नवी भृदुमाधवः वरो वराहो
वरेण्येषु महाश्वनः महाप्रसादो दमनः शत्रुहाशेतपिङ्गलः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधे शर्वपाश्यमुखस्त्वक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा मृतो गोवृषेश्वर साद्धशेर्वशुरादेतो विवश्वांसवितामृतः वैशसर्गो सुसंक्षेपो वेस्तरपर्यायो नरः ऋतो संवत्सरो मासः पक्षसङ्घासमापनः कलाकाष्ठलभामात्रा मुहूर्ताः क्षपाक्षणः वेश्यश्वेत्रप्रजाबीजं लिङ्गमाद्रास्तु निर्गमः शदशद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजादारं मोक्षद्वारं त्रिवेष्टपम् निर्वाणं भादनश्चैव ब्रह्मलोकपरागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामातृ देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणिः देवाते देवदेवर्षे देवासुरवरप्रदः देवासुरेश्वरो वेषो देवासुरमहेश्वरः सर्वदेवमयो चिन्तो देवतात्मात्मसम्भवः उद्भेत्रिविक्रमो वैतो विरजो नीरजो वरः एटो हस्तेश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोग्रवरसूक्ष्मः सर्वदेवस्तपोमयः स्वयुक्तशोभनो वज्रे प्रासानां प्रभवो व्ययः गुहकान्तो निजस्वर्गः पवित्रं सर्वपावनः शृङ्गे शृङ्गप्रियो बभ्रु राजराजो निरामयः अविरामश्वरगणो विराम सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतेश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो चिन्तशत व्रतशुचिः व्रताधिपरं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजस्य श्रीमान् श्रीवर्धनो जगत् श्रीमान् श्रीवर्धनो जगत् ॐ नम इति ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु जय श्री गुरुमहाराज जी की जय जय महामाई के जय जय स्वामी जी महाराज के जय जय गंगा माई के जय जय श्री श्री देवादि
वासुदेव महादेव के